श्रीयन्त्रोद्धारक हनुमत्स्तोत्रं पठिस् बालसुब्रह्मण्यं नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चन पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं त्रिंशत्कोटिबीजसमायुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरम् गदा अभयकरं हस्तौ हृदिस्थो सुहृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाक्येन सर्वदुन्मदभञ्जकम् सर्वदाभीष्टदाता सतां वै दृढमाहवे सर्वदाभीष्टदातारं <coughs> सतां वै दृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारम् सीतान्वेषण तत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयोधपम् किन्नराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनां वासिनं चक्रतीर्थस्य दक्षिणस्तगिरौ सदा तुङ्गाम्भोदितरङ्गस्य वातेन परिशोभिते

थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं द्विजोत्तमः वाञ्छितं लभते अभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रम् यशोऽर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् इन्द्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं कीर्तनं वा सर्वपापैः प्रमुच्यते इति श्रीव्यासराजकृत यन्त्रोद्धारकहनुमत्स्तोत्रम्